सर्वेभ्यो नमो नमः। मम नाम रीनाराणी बेहेरा। अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीसदाशिवपरिसरे शिक्षाशास्त्री प्रथमवर्षे पठामि। अद्य अहम् आचार्याणां सुशान्तकुमाररायमहोदयानां मार्गदर्शनेन समासप्रकरणम् इति विषये किञ्चित् वक्तुं प्रयासं करोमि। मान्याः, भवन्तः सर्वे जानन्ति, संक्षिप्तीकरणम् इति अर्थः नाम समासः, सम्भाषणं समासः। तथैव अनेकेषां पदानाम् एकपदीभवनं समासः इति उच्यते। समासस्य व्युत्पत्तिः भवति सम् उपसर्गपूर्वकात् अस् धातोः भावे घञ् प्रत्यये कृते समासः इति शब्दः निष्पद्यते। एकाधिकयोः पदयोः बहूनां पदानां च एकपदीकरणं सम्भाषणम् इति कथ्यते। समासे समासघटकपदानां पदार्थानां पृथक् पृथक् सत्ता न भवति। समस्तं पदम् एकं जायते। समाससमये पदानां विभक्तिलोपो भवति। समुदायात् पुनः विभक्तिः उत्पद्यते। यथा राज्ञः पुरुषः, राजपुरुष इति इदानीं पुनः राजपुरुष इत्यस्मात् विभक्तिः उत्पद्यते। तेन च राजपुरुषः इति पदं निष्पद्यते। समासः प्रायशः सुबन्तानां पदानां भवति, न तु तिङन्तानां पदानां। समासनिमित्तं परस्परं पदानां सामर्थ्यम् अपेक्षितम् अस्ति। समस्यते अनेकपदम् इति समासः। वस्तुतः समासस्य पञ्चभेदाः सन्ति, यथा केवलसमासः, अव्ययीभावसमासः, तत्पुरुषसमासः, बहुव्रीहिसमासः, द्वन्द्वसमासः इति। ततः वृत्त्यर्थ अवबोधकं वाक्यं विग्रहः, अर्थात् वृत्तेः अर्थबोधनाय यस्य वाक्यस्य प्रयोगः भवति सः विग्रहः। तर्हि का नाम वृत्तिः? परार्थाभिधाना वृत्तिः। विग्रहवाक्यस्य यः अवयवपदार्थः तस्मात् अवयवपदार्थात् परः अर्थात् भिन्नः विशिष्टः अर्थः या प्रतिपादयति सा वृत्तिः। यथा राज्ञः पुरुषः इति विग्रहे पदद्वयमस्ति। अनयोः भिन्नः विशिष्टः अर्थः राजसम्बन्धी पुरुषः इति वृत्तिः ज्ञापयति। वस्तुतः पञ्चवृत्तयः सन्ति, यथा कृत्तद्धितसमासै एकशेषसनाद्यन्तधातुरूपाः इति। कृदन्त कुम्भकारः, तद्धित दाशरथि। समास पीताम्बर एकशेष पितरौ, सनाद्यन्त पिपठीश इत्यादौ पञ्चवृत्तयः भवन्ति। विग्रहः द्विधा भवति, लौकिकविग्रहः अलौकिकविग्रहश्चेति। लोके भवः लौकिकः, यथा राज्ञः पुरुषः इति विग्रहः लोके प्रचलति। लोके न भवः अलौकिकः, यथा राजन् वंस् पुरुषः शु इत्यादिरूपेण विग्रहः नैव क्रियते, अतः अलौकिकः इति। सम्प्रति केवलसमासः। विशेषसंज्ञाविनिर्मुक्तः केवलसमासः, अर्थात् तत्पुरुष बहुव्रीह्यादीनां द्वन्द्वादीनां कृते नियमः प्रदत्तो अस्ति। तत्र पूर्वपदप्रधानः उत्तरपदप्रधानं च किञ्च स्त्रीतादिभिः सह एतेषां समासो भवति इति। किन्तु केवलसमासे कोऽपि नियमः नास्ति। यत्र एते नियमाः न प्राप्नुवन्ति तत्र टीकाद्वारेण भाष्यद्वारेण एव उच्यते। उदाहरणं यथा भूतपूर्वः, वागार्थविवा इत्यादयः। ततः अव्ययीभावः। प्रायेण पूर्वपदप्रधानः अव्ययीभावः।
अर्थात् अत्र पूर्वपदस्य प्राधान्यं विद्यते। अव्ययीभावसमासः त्रिविधः: अव्ययपूर्वपदः, अव्यय उत्तरपदः, अव्ययपदरहितः। विभक्त्यादि अर्थेषु अव्ययस्य समासः सुबन्तेन सह भवति, स च अव्ययीभावः। अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थभावात्ययासंप्रति शब्दप्रादुर्भाव पश्चात् यथानुपूर्व्य योग्यपद सादृश्य संपत्ति साकल्यान्तवचनेषु। अस्मिन् सूत्रे विभक्तिरिति पदेन केवलं सप्तमीविभक्तेः भानं भवति, यतो हि अन्यासां विभक्तीनां प्रयोगो लोके अस्मिन् न परिदृश्यते। उदाहरणस्वरूपम् अधिहरि हरौ इति, अध्यात्मनम् आत्मनि इति, सक्षत्रं क्षत्राणां सम्पत्तिः, अनुरूपं रूपस्य योग्यं, सतृणं तृणम् अपरित्यज्य, अनुज्येष्ठं ज्येष्ठस्य अनुपूर्वेण, सहरि हरेः सादृश्यम् इति। अवधारणार्थे यावत् इति अव्ययं सुबन्तेन सह समस्यते। उदाहरणं यथा यावत् श्लोकं, यावन्तः श्लोकाः। मर्यादा अभिविध्यर्थे आ इति अव्ययं सुबन्ते सह विकल्पेन समस्यते। उदाहरणं यथा आमुक्ति संसारः, आबालं हरिभक्तः। एतत् व्यतीतम् एते परि वहि अञ्चुतर अव्ययाः पञ्चम्यर्थे समर्थसुबन्तेन सह विकल्पेन समस्यते। उदाहरणं यथा अपविष्णु विष्णोः अप, परिविष्णु विष्णोः परि, बहिर्वनं वनात् बहिः, अपप्राक् प्राचः अप। मात्रार्थे सुप्रति इति अव्ययेन सह समस्यते। शाकस्य लेशः शाकप्रति, तथैव ज्ञानप्रति धनप्रति इत्यादयः। तिष्ठद्गु प्रभृतीनि च अस्मिन् गणे यानि सन्ति तानि अव्ययीभावसमासरूपाणि इति उच्यते। उदाहरणं यथा तिष्ठद्गु, तिष्ठन्ति गावः यस्मिन्, आयति गवम्, आयत्यः गावः यस्मिन् काले सायम् इत्यादयः। वंशवाच्येन अपि सः संख्याविकल्पेन समस्यते। यथा द्वौ मुनि वंशौ इति द्विमुनि, त्रयः मुनयः वंश्याः त्रिमुनि इत्यादयः। नदीभिश्च सूत्रानुसारेण नदीभिः साकं संख्या समस्यते। उदाहरणं सप्तगङ्गं द्विमुनम् इत्यादयः। अन्यपदार्थे च संज्ञायाम् अन्यपदार्थे विद्यमानं सुबन्तं नदीभिः सह नित्यं समस्यते संज्ञायाम्। उन्मत्तगङ्गं, लोहितगङ्गम् इत्यादि। ततः तत्पुरुषसमासः प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः। तत्पुरुषसमासस्य चत्वारः भेदाः सन्ति: व्यधिकरणतत्पुरुषः, समानाधिकरणतत्पुरुषः, द्विगुसमासः, नञ्तत्पुरुषसमासः इत्यादयः। यस्मिन् तत्पुरुषे पदद्वयम् असमानविभक्त्यन्तं भवति सः व्यधिकरणतत्पुरुषसमासः कथ्यते। यथा राज्ञः पुरुषः। उदाहरणे अस्मिन् पूर्वपदं राज्ञः इति षष्ठीविभक्त्यन्तम् अस्ति, उत्तरपदं पुरुषः इति प्रथमाविभक्त्यन्तम् अस्ति। अतः द्वयोः पदयोः समानविभक्त्यन्तत्वात्
अत्र व्यधिकरण तत्पुरुष समासः कथ्यते। सः व्यधिकरण तत्पुरुषः सप्तविधः, यथा द्वितीया तत्पुरुष, तृतीया तत्पुरुष, चतुर्थी तत्पुरुष, पंचमी तत्पुरुष, षष्ठी तत्पुरुष समासः, सप्तमी तत्पुरुष समासः, प्रथमा तत्पुरुषः इत्यादयः। द्वितीयान्तं शुवन्तं श्रित आश्रित अतीत पतित गत अत्यस्त प्राप्त आपन्नादिभिः सह समस्यते। उदाहरणं कष्टं श्रितः कष्टश्रितः, नरकं श्रितः नरकश्रितः, कृष्णम् आश्रितः कृष्णाश्रितः, दुःखम् अतीतः दुःखातीतः, कूपं पतितः कूपपतितः, नरकं पतितः नरकपतितः, ग्रामं गतः ग्रामगतः, तरङ्गात् अत्यस्तः तरङ्गात्यस्तः, तुहिनाम् अत्यस्तः तुहिनात्यस्तः, सुखं प्राप्तः सुखप्राप्तः, सुखम् आपन्नः सुखापन्नः, दुःखम् आपन्नः दुःखापन्नः इत्यादयः। द्वितीयान्तं शुवन्तं गम्यादिभिः सह समस्यते। ग्रामंगमी ग्रामगमी, ग्रामम् आगामी ग्रामागमी, ओदनं बुभुक्षुः ओदनबुभुक्षुः इत्यादयः। द्वितीयान्तं खट्वाङ् निन्दार्थकपदेन सह समस्यते, यथा खट्वाम् आरूढः खट्वारूढः, जाल्मः इत्यर्थः। तृतीया तत्पुरुषः तृतीयान्तस्य कर्तुः करणस्य च तप्रत्ययान्तेन सह समस्यते। उदाहरणं यथा नखैः भिन्नः नखभिन्नः, हस्तैः पूजितः हस्तपूजितः, हरिणात् त्रातः हरित्रातः, विश्वनाथेन रचितं विश्वनाथरचितं, रामेण उक्तं रामोक्तं, हरिणा दृष्टः हरिदृष्टः इत्यादयः। तृतीयान्तं सुवन्तं पूर्व सदृश सम उन्नाथ कलह श्लक्ष्ण अपराधिभिः सह समस्यते। उदाहरणं यथा मासेन पूर्वः मासपूर्वः, पित्रा सदृशः पितृसदृशः, पित्रा समः पितृसमः, धान्येन ऊनं धान्योनम् इत्यादयः। चतुर्थी तत्पुरुषः चतुर्थ्यन्तपदानां तदर्थ बलि हित सुख रक्षितादिभिः पदैः सह समस्यते। उदाहरणं यथा सुवर्णाय कुण्डलं सुवर्णकुण्डलं, रामाय अयं रामार्थः, देवाय इयं देवार्था, बालकाय इदं बालकार्थं, भूतेभ्यः बलिः भूतबलिः, गोभ्यः हितं गोहितं, गोभ्यः सुखं गोसुखं, राक्षसाय बलिः राक्षसबलिः, जनाय सुखं जनसुखम् इत्यादयः। पंचमी तत्पुरुषः पंचमी विभक्त्यन्तं पदं भय भीत भीति भी इत्यादिभिः सह समस्यते। उदाहरणं यथा चौरात् भयं चौरभयं, धर्मात् भीतः धर्मभीतः, सर्पात् भीतिः सर्पभीतिः, सिंहात् भीः सिंहभीः। पंचम्यन्तं पदं अपेत अपोढ मुक्त पतित अपत्र स्तादिपदैः सह समस्यते। उदाहरणं यथा सुखात् अपेतः सुखापेतः, स्वर्गात् पतितः स्वर्गपतितः, कल्पनायाः अपोढः कल्पनापोढः, तरङ्गात् अपत्रस्त तरङ्गापत्रस्त, चक्रात् मुक्तः चक्रमुक्तः इत्यादयः। पंचम्यन्तं स्तोक अन्तिक दुरार्थक कुच्छ्रादि पदैः शुवन्तस्य समासो भवति, सः च पंचमी तत्पुरुषः इति उच्यते। उदाहरणं यथा स्तोकात् मुक्तः स्तोकमुक्तः, अन्तिकात् आगतः अन्तिकागतः, दूरात् आगतः दूरागतः, कुच्छ्रात् आगतः कुच्छ्रात् गतः इति। षष्ठी तत्पुरुष समासः षष्ठ्यन्तपदस्य शुभन्तैः साकं समस्यते। साधारणतः सम्बन्धविवक्षायां षष्ठी तत्पुरुष समासो भवति, यथा देशस्य सेवकः
देशसेवकः, देवस्य पत्नी देवपत्नी, वृक्षस्य छाया वृक्षछाया। षष्ठीसमासः कुत्र न भवति तद् मुख्यतः ज्ञातव्यम् अस्ति। निर्धारणे षष्ठी नैव समस्यते। उदाहरणं नॄणां श्रेष्ठः, छात्राणां पटु इत्यादयः। व्याकरणस्य अध्यापकः व्याकरणाध्यापकः, देशस्य भर्ता देशभर्ता इत्यादयः। ततः सप्तमी तत्पुरुषः, सप्तम्यन्तं पदं सौण्डादिभिः सह समस्यते। सौण्डादिः कश्चन गणः अस्ति, तस्मिन् गणे ये शब्दाः सन्ति तेषां शब्दानां योगे सप्तमी तत्पुरुषसमासः भवति। सौण्डादिगणे पठिताः शब्दाः भवन्ति सौण्ड, धूर्त, कितव, प्रवीण, संवीत, अन्तर, अधि, पंडित, पटु, कुशल, चपल, निपुण इत्यादयः। उदाहरणानि पश्यन्तु। अख्येषु सौण्ड, अख्यसौण्डः। द्यूते कितवः, द्यूतकितवः। वेदे पण्डितः, वेदपण्डितः। कार्ये चपल, कार्यचपलः। काव्ये कुशलः, काव्यकुशलः इत्यादयः। सप्तम्यन्तं पदं सिद्ध, शुष्क, पक्व, वन्ध्यादिभिः सह समस्यते। उदाहरणं यथा काश्यां सिद्धः, काशीसिद्धः। आतपे शुष्कः, आतपशुष्कः। कटाहे पक्वः, कटाहपक्वः। चक्रे बन्धः, चक्रबन्धः। सप्तम्यन्तं पदं निन्दार्थकैः सह समस्यते। उदाहरणं यथा तीर्थे ध्वंख्य, तीर्थध्वंख्य। तीर्थे काकः, तीर्थकाकः इत्यादयः। प्रथम तत्पुरुषः पूर्व, अपर, अधर, उत्तर इत्येतेषाम् अवयवैः सह समस्यते। उदाहरणं यथा पूर्वं कायस्य पूर्वकायः, अपरं कायस्य अपरकायः। मध्यम् अन्नः, मध्याह्नः। पूर्वम् अन्नः, पूर्वाह्नः। सायम् अन्नः, सायाह्नः इत्यादयः। नपुंसक अर्धशब्दः अवयवेन सह समस्यते। उदाहरणम् अर्धं पपल्या, अर्धपिपली इत्यादयः। समानाधिकरणे तत्पुरुषसमासे कर्मधारय समासः। समानम् अधिकरणं ययोः पदयोः सह समानाधिकरणः। यस्मिन् तत्पुरुषे विग्रहवाक्ये पूर्वपदम् उत्तरपदं च पदद्वयमपि समानविभक्त्यन्तं सः समानाधिकरणतत्पुरुषः कथ्यते। यथा नीलः घटः। अत्र पूर्वपदं नीलः इति प्रथमान्तविभक्त्यन्तम्, उत्तरपदं घटः इत्यपि प्रथमाविभक्त्यन्तमेव। अतः पदद्वयस्य समानविभक्त्यन्तत्वात् अत्र समानाधिकरणतत्पुरुषः। अयं समासः कर्मधारयसमासः अपि कथ्यते। कर्मधारयस्य नवभेदाः सन्ति। विशेषणपूर्वपदः, विशेषणोत्तरपदः, विशेषण उभयपदः, उपमानपूर्वपदः, उपमानोत्तरपदः, अवधारणपूर्वपदः, संभावनापूर्वपदः, संभावना उत्तरपदः, मध्यपदलोपः, मयूरवंशकादयः चेति। विशेषणपूर्वपदकर्मधारयः। यदा पूर्वपदं विशेषणं भवति, उत्तरपदं च विशेष्यं भवति, तदा सः समानाधिकरणतत्पुरुषः विशेषणपूर्वपदः इति उच्यते। उदाहरणं यथा नीलोत्पलं, रक्तोत्पलं, महादेवः, एकपुरुषः, एकनाथः। दिग्वाचकशब्दः संख्यावाचकशब्दस्य संज्ञार्थे समासो भवति, स च कर्मधारयः। उदाहरणं यथा सप्तर्षयः, पञ्चब्राह्मणाः इत्यादयः। तद्धितपदमपि उत्तरे विद्यमाने कर्मधारयः भवति। उदाहरणं यथा पौर्वशालः, षण्मातुरः इत्यादयः। विशेषणोत्तरपदकर्मधारयः। यस्मिन् कर्मधारये पूर्वपदं विशेष्यम् उत्तरपदं च विशेषणं भवति, स विशेषणोत्तरपदः इति उच्यते।
कुत्सितवाचिनी सुवन्तानि कुत्सवचनैः सुवन्तैः सह समस्यते स च तत्पुरुषसमासः। उदाहरणं वैयाकरणखसूची मीमांसादुर्दुरटः जातिवाची सुवन्तपदं प्रशंसावचनैः सह समस्यते। उदाहरणं गोमल्लिका गोप्रकाण्डम् इत्यादयः। युवशब्दः खलति पलित वलीन जरति इत्यादिभिः सह समस्यते। उदाहरणं यथा युव खलतिः युव पलितः युव जरतिः इत्यादयः। ततः विशेषण उभयपद कर्मधारयः। यस्मिन् कर्मधारये पूर्वपदं उत्तरपदं चेति पदद्वयं विशेषणं भवति सः विशेषण उभयपद कर्मधारयः। उदाहरणं यथा उक्तानुक्तं कृताकृतं दृष्टादृष्टं शीतोष्णं चराचरम् इत्यादयः। विशेष्य उभयपद अवधारणपूर्वपद कर्मधारयः। यस्मिन् कर्मधारये पूर्वपदम् उत्तरपदं च विशेष्यं भवति तत्र विशेष्य उभयपद कर्मधारये समासः भवति। उदाहरणं रामः एव कृष्णः रामकृष्णः गुरु एव देवः गुरुदेवः रामराजः गुरुब्रह्मा इत्यादयः। विद्या एव धनं विद्याधनं सुहृद एव बन्धु सुहृद्बन्धु इत्यादयः। उपमानपूर्वपद कर्मधारयः। उपमान उपमेययोः समासः उपमानपूर्वपदः कर्मधारयः इति कथ्यते। अस्मिन् समासे उपमानस्य पूर्वप्रयोगः भवति। उदाहरणं यथा घन इव श्यामः घनश्यामः चन्द्रः इव आह्लादकः चन्द्राह्लादकः शङ्खः इव पाण्डुरः शङ्खपाण्डुरः इत्यादयः। उपमानोत्तरपदकर्मधारयः। एष अपि उपमान उपमेययोः एव समासः किन्तु अत्र उत्तरपदम् उपमानं भवति। उदाहरणं यथा मुखं कमलम् इव मुखकमलं कपिः कुञ्जरः इव कपिकुञ्जरः इत्यादयः। पूज्यमानानां शब्दानां वृन्दारकादिभिः सह समस्यते। उदाहरणं गौः वृन्दारकः इव गोवृन्दारकः पुरुषः नाग इव पुरुषनागः नाम पूर्वपदकर्मधारयः। एतादृशः समासः विशेषणं विशेष्येण बहुळम् इति सूत्रेण भवति। अत्र विग्रहे विशेषरूपेण संज्ञाशब्दस्य प्रयोगः भवति। यथा मथुरा इति नगरी मथुरानगरी आम्र इव वृक्षः आम्रवृक्षः हिमालयः इति पर्वतः हिमालयपर्वतः इत्यादयः। मध्यपदलोपः कर्मधारय समासः। अस्मिन् कर्मधारय समासे मध्यपदस्य लोपः भवति। अस्य समासस्य नाम मध्यपदलोपी समासः इति उच्यते। अत्र शाकपार्थिवादीनां सिद्धये उत्तरपदलोपसंख्यानम् इति वार्तिकेन समासो भवति। यथा शाकप्रियः पार्थिवः शाकपार्थिवः देवपूजकब्राह्मणः देवब्राह्मणः इत्यादयः। ततः मयूरव्यंजकादिकर्मधारयः। एतादृशः समासः मयूरव्यंजकादि तत्पुरुषः कथ्यते। यत्र समासः तस्य सामान्यनियमेन तत्पुरुषः न सम्भवति किन्तु संस्कृतवाङ्मये तस्य प्रयोगः दृश्यते। तदर्थं पाणिनेः सूत्रमस्ति मयूरव्यंजकादयस्य। यथा व्यंजकः मयूरः मयूरव्यंजकः अन्यः राजा राजान्तरम् अन्यः ग्रामः ग्रामान्तरं निश्चितं प्रचितं निश्चप्रचम् इत्यादयः। सम्प्रति दिगुः समासः। कर्मधारयस्य एकः मुख्यभेदः दिगुः अपि अस्ति। कर्मधारयभेदे दिगुः संख्यापूर्वदिगुः अर्थात् यत्र समासस्याद्यभागे संख्या भवति तत्र दिगुसमास इति। किन्तु अव्ययभावसमासस्य नदीवाचकैः वंश्यादिभिः संख्यासंज्ञोत्तरेण विना अन्यत्र सर्वत्र दिगुसमास अयं भवति। अयं दिगुसमासः त्रिधा भवति। यथा समाहारदिगुः तद्धितार्थोत्तरपददिगुः उत्तरपददिगुः।
समाहारदिगुः समाहारार्थे संख्यया सह समस्यते। उदाहरणं यथा चतुर्णां युगानां समाहारः चतुर्युगं, त्रयाणां भुवनानां समाहारः त्रिभुवनम्। तद्धितोत्तरपददिगुः यत्र संख्यया सह तद्धितोत्तरपदस्य समासो भवति तत्र तद्धितोत्तरपददिगुरिति उच्यते। यथा द्वैमातुरः द्वयः मात्रः अपत्यं पुमान्। अत्र मातुरः इत्यत्र तद्धितान्तमस्ति। षण्मातुरः षण्णां मातॄणाम् अपत्यं। पञ्चगवधनः पञ्चसखप्रियः इत्यादयः। ततः कुसमासः कुत्सितार्थे कु इत्यस्य सुबन्तेन सह समस्यते। उदाहरणं यथा कुत्सितपुरुषः कुपुरुषः, कुत्सितः जनः कुजनः, कुत्सितं धनं कुधनम् इत्यादयः। ततः प्रादिसमासः प्रादिनं सह सुबन्तस्य समासो भवति, स प्रादिसमास इति कथ्यते। उदाहरणं शोभनः यनः जनः सुजनः, शोभनः देवः सुदेवः, शोभनः लोकः सुलोकः, शोभनः पुरुषः सुपुरुषः। प्रगतः आचार्यः प्राचार्यः, अतिक्रान्तः मालाम् अतिमालः, निष्क्रान्तः वाराणस्याः निर्वाराणसी, अतिक्रान्तात् श्वानम् अतिश्वी, परिग्लानः अध्ययनाय पर्यध्ययनः इत्यादयः। सम्प्रति नयसमासः निषेधार्थे नयसमासो भवति। यथा न विवादः अविवादः, न वृक्षः अवृक्षः, न देवः अदेवः। किन्तु स्वरवर्णादिशब्दपरे सति नकारस्य स्थाने अन् इति आदेशो भवति। उदाहरणं यथा न उपलब्धिः अनुपलब्धिः, न अश्वः अनश्वः, न इच्छा अनिच्छा, न ईशः अनीशः, न इति अनीति इत्यादि। अयं च सर्वोऽपि समासः स्वविवक्षितः। ततः उपपदसमासः उपपदस्य समर्थेन सुबन्तेन सह समासो भवति, स उपपदसमासः इति कथ्यते। उदाहरणं कुम्भं करोति इति कुम्भकारः, निशां करोति इति निशाकरः, प्रियं वदति इति प्रियंवदः, वंशं वदति इति वंशवदः इत्यादयः। सम्प्रति बहुव्रीहिसमासः यस्मिन् समासे पदद्वयं कस्यचित् अन्यपदस्य विशेषणरूपाणि भवन्ति सः समासः बहुव्रीहिसमासः कथ्यते। बहुव्रीहिशब्दस्य अर्थः बहवः व्रीहयः, यस्य स बहुव्रीहि। बहुव्रीहिरित्यनेन राजा इत्यस्य अर्थः भवति। प्रायेण अन्यपदार्थप्रधानः बहुव्रीहि इत्यस्य लक्षणमस्ति। पीतम् अम्बरं यस्य सः पीताम्बरः, पीताम्बर इत्यनेन विष्णुरिति अर्थः। अयं च बहुव्रीहिसमासः द्विविधः, यथा समनाधिकरणबहुव्रीहि व्यधिकरणबहुव्रीहि इति। समनाधिकरणबहुव्रीहि यस्मिन् बहुव्रीहौ विग्रहवाक्ये पदद्वयमपि समानविभक्त्यन्तं भवति सः समनाधिकरणबहुव्रीहि। परन्तु अन्यपदार्थस्य बोधकं यत् इति पदविग्रहे यादृशविभक्त्यन्तं भवति तद् विभक्त्यर्थनाम्ना व्यवहारः क्रियते। यथा पीतमम्बरम् इत्यत्र पदद्वयं प्रथमान्तं, किन्तु अन्यपदबोधकं यद् इति पद यस्य इति षष्ठ्यर्थं ज्ञापयति इति कृत्वा अयं षष्ठ्यर्थबहुव्रीहिः। अयं च बहुव्रीहिसमासः षोडशः भवति। द्वितीयार्थबहुव्रीहिः, तृतीयार्थबहुव्रीहिः, चतुर्थ्यर्थबहुव्रीहिः, पञ्चम्यर्थबहुव्रीहिः, षष्ठ्यर्थबहुव्रीहिः, सप्तम्यर्थबहुव्रीहिः। द्वितीयार्थबहुव्रीहिः उदाहरणं प्राप्तमुदकं जं स प्राप्तोदकम्। तृतीयार्थबहुव्रीहिः पीतं दुग्धं येन सह पीतदुग्धः। चतुर्थ्यर्थबहुव्रीहिः दत्तं धनं यस्मै स दत्तधनः। पञ्चम्यर्थबहुव्रीहिः पतितानि पत्राणि यस्मात् सः पतितपत्रः। षष्ठ्यर्थबहुव्रीहिः पीतमम्बरं यस्य सः पीताम्बरः। सप्तम्यर्थबहुव्रीहिः पुण्यं सलीलं यस्यां सा पुण्यसलीला।
इत्यादयः। व्यधिकरणबहुव्रीहिः यस्मिन् बहुव्रीहौ पदद्वयं समानविभक्त्यन्तं न भवति अपि तु एकं पदं प्रथमान्तम् अपरं च षष्ठ्यन्तं सप्तम्यन्तं वा भवति सः व्यधिकरणबहुव्रीहिः इति कथ्यते। यथा वीणापाणौ यस्य सः वीणापाणिः। नारदः तुम्बुरुश्च सरस्वती वा। अत्र वीणा इति प्रथमान्तं पाणौ इति सप्तम्यन्तम् अतः उभयत्र भिन्न विभक्त्यन्तत्वात् व्यधिकरणबहुव्रीहिः इति उच्यते। तथैव चन्द्रः शेखरे यस्य सः चन्द्रशेखरः अर्थात् शङ्करः। शङ्खः पाणौ यस्य सः शङ्खपाणि विष्णुः नामधेयः। भाले चन्द्रः यस्य सः भालचन्द्रः शिवनामधेयः। कण्ठे कालः यस्य सः कण्ठेकालः शिवनामधेयः। संख्योत्तरपदबहुव्रीहिः अव्यय आसन्न अदूर अधिकादिभिः शब्दैः सह संख्या समस्यते। उदाहरणं यथा दशानां समीपे ये सन्ति ते उपदशाः, विंशतिः समीपे ये सन्ति ते उपविंशः, त्रिंशतः अदूराः अदूरत्रिंशः, पञ्चाशतः अधिकाः अधिकपञ्चाशाः, शतस्य समीपे ये सन्ति ते उपशताः, पंचविंशतेः आसन्नाः आसन्नपञ्चविंशा। संख्योभयपदबहुव्रीहिः एको वा द्वौ वा एकद्विः द्वौ वा त्रयो वा द्वित्राः त्रयः वा चत्वारः वा त्रिचतुराः पञ्च वा षड् वा पञ्चशाः। ततः सः पूर्वपदबहुव्रीहिः तृतीयान्त सः पदेन सह बहुव्रीहि समासः भवति। अत्र प्रकृते सः इत्यस्य स्थाने स इति विकल्पेन आदेशो भवति। उदाहरणं यथा पुत्रेण सह वर्तमानः सपुत्रः सः पुत्रः, परिवारेण सह वर्तमानः सपरिवारः सः परिवारः, कर्मकेण सह वर्तमानः सकर्मकः सः कर्मकः। ततः व्यतिहारलक्षणबहुव्रीहिः प्रहरणविषये तृतीयान्तस्य सप्तम्यन्तस्य च बहुव्रीहि समासो भवति। अयं च बहुव्रीहिः सर्वदा अव्ययं भवति इति। उदाहरणं यथा केशेषु केशेषु गृहीत्वा इदं युद्धं प्रभृतं केशा केशी, बाहौ बाहौ गृहीत्वा इदं युद्धं प्रभृतं बाहु बाहवी, हस्तैः हस्तैः प्रहृत्य इदं युद्धं हस्ता हस्ती। ततः दिगन्तराळबहुव्रीहिः दिशाम् अन्तराळ अवबोधने बहुव्रीहि समासो भवति। उदाहरणं यथा दक्षिणस्याः पूर्वस्याः दिशोः यदन्तराळं दक्षिणपूर्वा, पूर्वस्याः उत्तरस्याः च दिशो यदन्तराळं पूर्वोत्तरा, उत्तरस्याः पश्चिमायाः च दिशोः यदन्तराळम् उत्तरपश्चिमा यत्नामं वायव्यकोणः। ततः नञ् बहुव्रीहिः अविद्यमानः पुत्रः यस्य सः अपुत्रः, अविद्यमानम् अपत्यं यस्य सः अनपत्यः, अविद्यमाना मेधा यस्य सः अमेधः। स्वादिपूर्वपदबहुव्रीहिः शोभनः गन्धः यस्य सुगन्धिः, उद्गतः गन्धः यस्य स उद्गन्धिः, नास्ति दया यस्य सः निर्दयः, शोभनौ पादौ यस्य सः सुपाद, द्वौ पादौ यस्य स द्विपाद, शोभनाः दन्ताः यस्य स सुदन्। ततः उपमानपूर्वपदबहुव्रीहिः अजस्य आननम् इव आनं यस्य सः गजाननः, उष्ट्रस्य मुखम् इव मुखं यस्य स उष्ट्रमुखः, घटः इव उदः यस्याः सा घटोऽग्निः इति। सम्प्रति द्वन्द्वसमासः प्रायेण उभयप्रधानः द्वन्द्वः च इत्यस्मिन् अर्थे द्वन्द्वसमासो भवति। चकारस्य चत्वारः अर्थाः सन्ति यथा समुच्चय, अन्वाचय, इतरेतर, समाहारादिभेदेन। यत्र द्वयोः पदयोः एकस्यां क्रियायाम् अन्वयः भवति तत्र समुच्चयः। उदाहरणं यथा ईश्वरं गुरुं च भजस्व। यत्र क्रियाद्वयं भवति किञ्च एकस्यां क्रियायाम् आनुषङ्गिकत्वेन सम्बन्धो भवति तत्र अन्वाचयः। उदाहरणं यथा भिक्षामट गाङ्चानय। यत्र परस्परं पदानां सापेक्षत्वेन सम्बन्धो भवति तत्र इतरेतरः। उदाहरणं यथा रामश्च लक्ष्मणश्च रामलक्ष्मणौ।
समूहः इत्यस्य अर्थः समाहारः, अतः समाहारविवक्षायां समाहारद्वन्द्वसमासः भवति। स च नित्यनपुंसक एकवचने प्रयोगो भवति, यथा पाणिश्च पादश्च इति अनयोः समाहारः पाणिपादम्। द्वन्द्वसमासे पूर्वनिपातानाम् अर्थानां केचन नियमाः वर्तन्ते। धर्मादिष्वनियमः, धर्मशब्दस्य पूर्वपरः निपातः इति नियमः नास्ति, यथा अर्थधर्मो धर्मार्थः। द्वन्द्वे हि द्वन्द्वसमासे पूर्वनिपातः भवति, यथा हरश्च हरिश्च इति हरिहरौ। अजाद्यन्तं स्वरादिप्रातिपदिकस्य आदौ निपातः भवति, यथा कृष्णश्च ईशश्च इति ईशकृष्णौ। अल्पाच्चरतम् अल्पस्वरवर्णविशिष्टस्य प्रातिपदिकस्य पूर्वनिपातः भवति। उदाहरणं शिवश्च केशवश्च शिवकेशवौ। लघ्वक्षरं पूर्वं यत्र द्वयोः पदयोः समानः स्वरवर्णः भवति तत्र आदि विद्यमानस्य लघ्वाक्षरविशिष्टस्य पूर्वनिपातः भवति। उदाहरणं तथा कुशश्च काशश्च कुशकाशौ। धातुज्यायसः अयं नियमस्तु भातॄणां विषये दृश्यन्ते। अतः युधिष्ठिरश्च अर्जुनश्च युधिष्ठिरार्जुनौ। समाहारद्वन्द्वविषये नियमः। द्वन्द्वस्य प्राणितुर्यसेनाङ्गानां प्राण्यङ्गतुर्याङ्गसेनाङ्गानां समाहारद्वन्द्वसमासः भवति। उदाहरणं पाणि च पादौ च एतेषां समाहारः पाणिपादम्। मार्दङ्गिकाश्च पाणविकाश्च एतेषां समाहारः मार्दङ्गिकपाणविकं। रथिकाश्च अश्वारोहश्च रथिकाश्वारोहम् इत्यादयः। गवाश्वप्रभृतीनि च अस्मिन् गणे पठितानां शब्दानां समासः भवति। उदाहरणं गावश्च अश्वाश्च एतेषां समाहारः गवाश्वम्। एकशेषसमासः। एकशेषः नाम एक एव अवशिष्यते, अन्यः लुप्यते इत्यर्थः। पुंसा सह स्त्रियः समासे पुमान् शिष्यते। उदाहरणं हंसश्च हंसीश्च च हंसौ। भ्राता च भगिनी च भ्रातरौ। भ्राता च स्वसा च भ्रातरौ। पुत्रश्च दुहिता च पुत्रौ। क्षुद्रप्राणिनामपि समाहारः भवति। यूकश्च अळिकं च इत्यनयोः समाहारः यूकाळिकम्। कृमिश्च कीटश्च इत्यनयोः समाहारः कृमिकीटम्। त्यदादीनि सर्वैः नित्यम्, अर्थात् त्यदादिभिः सह समासे त्यदादिः सर्वदा शिष्यते। उदाहरणं यथा रामश्च सश्च तौ। रामश्च अहं च आवां। रामश्च त्वं च युवाम् इत्यादयः। एतद् उक्त्वा अहम् अत्र विरमामि। नमो नमः।